गत दिवसे विषमालंकारः निरूपितः। तत्र अवलोकितं यत् यत्र द्वयोः पदार्थयोः अनुचितः संसर्गः वर्ण्यते तत्र विषमालंकारः भवति। अयं चतुर्विधः भवति इति एतत् सर्वं काव्यप्रकाशम् आश्रित्य प्रतिपादितम्। अद्य अधिकालंकारस्य प्रसंगः वर्तते। तत्र अधिकालंकारस्य लक्षणं काव्यप्रकाशकृता एवं कृतम्। महतोर्यन्महीयांसौ आश्रिताश्रययोः क्रमात् आश्रयाश्रयिणौ स्याताम् तनुत्वेपि अधिकं तु तत्। तत् यधिकम् अधिकालंकारः भवति। यत्र आधेयस्य आधारस्य वा अधिकता वर्ण्यते। यत्र आधारापेक्षया आधेयस्य एवं आधेयापेक्षया आधारस्य अधिकता वर्ण्यते तत्र अधिक नामकः अलंकारः भवति। तत् अधिकं भवति। कदा तत् अधिकं भवति? तो यदा अथवा यत्र अलंकारे आश्रयाश्रयिणौ स्याताम्। आश्रयः आधारः एवं आश्रयी आश्रयः वर्तते यस्य स आश्रयी आधेयः उच्यते। यत्र आश्रयाश्रयिणौ यौ स्तः तौ स्याताम् भवेताम्। कदा? तर्हि उच्यते आश्रिताश्रययोः क्रमात्। आश्रिताश्रययोः अत्र पूर्वम् आश्रित शब्दः प्रयुक्तः। तदनन्तरम् आश्रय शब्दः प्रयुक्तः। अतः आश्रिताश्रययोः अत्र पूर्व प्रयुक्तस्य आश्रित शब्दस्य तदर्थस्य वा आश्रयाश्रयिणौ इत्यत्र पूर्वं प्रयुक्तेन
आश्रय शब्देन तदर्थेन वा अन्वयः भवति। पुनः आश्रिताश्रययोः अत्र आश्रय पदं पश्चात् प्रयुक्तम्, अतः आश्रय शब्दस्य अन्वयः आश्रयाश्रयिणौ इत्यत्र प्रयुक्तेन आश्रयी शब्देन तदर्थेन वा भवति। अर्थः भवति यत् महतोः विशालयोः आश्रिताश्रययोः महीयांशौ विशालौ आश्रयाश्रयिणौ स्याताम् तत् अधिकं भवति। तनुत्वे अपि तनुशब्दः यत्र अल्पस्य बोधकः, अतः अल्पत्वे सत्यपि तनुत्वे सत्यपि अल्पत्वे सत्यपि क्रमात् क्रमेण यत् महीयांशौ स्याताम् महीयस्तया वर्ण्येते, तर्हि वाक्यार्थः भवति महतोः बृहतोः अर्थात विशालयोः आश्रिताश्रययोः अर्थात आधाराध्येययोः सतोः आश्रयाश्रयिणौ आधाराध्येयौ तनुत्वे सत्यपि अल्पत्वे सत्यपि क्रमात् क्रमेण यत् महीयांशौ स्याताम् यत् महीयस्तया वर्ण्येते तत् अधिकं भवति अलङ्कारः, तद् द्विविधं तत् अधिकं भवति। अत्र एवं वर्तते, प्रथमम् अधिकं तत्र भवति यत्र आश्रितम् अर्थात आधेयम् विशालं भवति। एवं आधेये विशाले सत्यपि तदपेक्षया तनुः अपि अल्पः अपि आश्रयः आधारः यत्र वर्णनीयस्य उत्कर्षं बोधयितुं महीयस्तया वर्ण्यते, महीयांशात् महीयस्तया वर्ण्यते, तत् एकम् अधिकं भवति। एवं द्वितीयम् अधिकं तत्र भवति यत्र आश्रयः विशालः भवति। आश्रये विशाले सति
आधारे विशाले सति तस्य आधारस्य अपेक्षया अल्पः अपि आधेयः यत्र वर्णनीयस्य उत्कर्षं बोधयितुं महीयस्तया महत्त्वेन वर्ण्यते तत् द्वितीयम् अधिकं भवति। तर्हि प्रथमे अधिके किं भवति? आश्रितम् आधेयं यत् भवति तद् वस्तुतः तद् विशालं भवति। आधेयं यत् वर्तते तो आधेये महति सत्यपि आधेयापेक्षया अल्पः अपि यः आधारः भवति स आधारः विशालतया आधेयापेक्षया विशालत्वेन वर्ण्यते। किंतु द्वितीये अधिके आधारः विशालः भवति तो आधारे विशाले सति आधारापेक्षया आधेयं यद्यपि तनु भवति अल्पं भवति किंतु तत् आधेयम् एव आधारापेक्षया महत्त्वेन वर्ण्यते। अत्र आश्रित शब्दः प्रयुक्तः। आश्रित शब्दस्य अर्थः भवति आधेयः। यः पदार्थः कुत्रचित् तिष्ठति स उच्यते आधेयः। यथा भूतले जलं तिष्ठति तडागे जलं तिष्ठति तर्हि तडागः वर्तते आधारः आधेयं भवति जलं। जलं तडागे भूतल विशेषे तिष्ठति। लेखनी फलके स्थापिता भवति तर्हि लेखनी वर्तते आधेय पदार्थः आश्रित पदार्थः। फलकं यत् वर्तते काष्ठफलकं तत् आधारः आश्रयः वा उच्यते। अस्मिन् अलंकारे एवं क्वचित् आधेय पदार्थः विशालः भवति। आधारापेक्षया अल्पः भवति आधेयः। तो अल्पस्यापि आधेयस्य अधिकता क्वचित वर्ण्यते।
एवं क्वचित आधेय पदार्थः एव विशालः भवति, तदपेक्षया आधारः स्वल्पः भवति। तथापि स्वल्पस्य आधारस्य आधेयापेक्षया अधिकता अत्र वर्ण्यते। लक्षणे उक्तम् यत् आश्रिताश्रययोः महतोः सतोः। अत्र आश्रिताश्रययोः सप्तमी द्विवचनं वर्तते। महतोः इत्यत्रापि सप्तमी द्विवचनं। तत्र सती सप्तमी अत्र अस्ति। आश्रिते महति सति अथवा आश्रये महति सति क्रमात् अर्थात आश्रिते महति सति आश्रयः यदि महीयान् स्यात् एवं आश्रये महति सति आश्रयी आधेय पदार्थः यदा महीयान् स्यात् तदा अधिकं भवति। अत्र आश्रयाश्रयिणौ यद्यपि स्वल्पौ भवतः किंतु तनुत्वेपि तौ आश्रयाश्रयिणौ महीयस्तया वर्ण्येते। अधिकं स्फुटत्वम् उदाहरणेन भविष्यति। वृत्तौ कारिका प्रयुक्तस्य शब्दस्य विवरणं क्रियते। आश्रितम् आधेयम्, आश्रितम् आधेयम् उच्यते। आश्रयः कः अस्ति तदाधारः, तस्य आधेयस्य आधारः आश्रयः उच्यते। तयोः महतोः अपि विषये, तयोः महतोः अपि सतोः। टीकाकारैः आश्रिताश्रययोः इत्यस्य व्याख्यानं सती सप्तमीम् आश्रित्य विहितम्, किंतु वृत्ति ग्रंथ दर्शनेन प्रतीयते यत् आश्रिताश्रययोः अत्र सप्तमी वैषयिकाधिकरणे अस्ति। अतएव महतोः अपि विषये इति विषय पदं प्रयुक्तं मम्मटेन। टीकाकृतां व्याख्यानं भावार्थस्य प्रतिपादनं वर्तते। तत्तयोः महतोः अपि विषये
तदपेक्षया तनु स्वल्पौ अपि आश्रयाश्रयिणौ प्रस्तुत प्रकर्ष विवक्षया प्रस्तुतस्य अर्थस्य प्रकर्षस्य विवक्षया यथाक्रमं क्रमेण यत् अधिकतरां व्रजतः अधिकतरतां प्राप्नुतः तत् इदं द्विविधम् अधिकं भवति। अधिकं नाम अलंकारः भवति। तत्र क्रमेण उदाहरणं दीयते। तत्र प्रथमम् उदाहरणम् अस्ति अहो विशालं भूपाल भुवनत्रितयोदकं त्रितयोदरं मातिमातुमशक्योऽपि यशो राशिः यदत्र ते। अत्र कविः वक्तुम् इच्छति यत् हे भूपाल, हे राजन, भुवनत्रितयस्य त्रिलोक्याः यत् उदरं वर्तते अर्थात मध्यम वर्तते त्रिलोक्याः भुवनत्रयस्य अभ्यंतर भागः यः अस्ति सः भुवनत्रयाभ्यन्तरम् इति यावत् विशालं वर्तते। त्रिलोक्याः अंतरालभागः विशालः अस्ति। भुवनत्रितयोदरं कियद् विशालं वर्तते इति वक्तुं न शक्यते। एतस्य विशालतां ज्ञात्वा आश्चर्यं भवति। अतः अहो पदं प्रयुक्तं। हे राजन, भुवनत्रितयस्य उदरम अभ्यंतरम विशालम अभ्यंतरम आश्चर्यस्य विषयः वर्तते। तत्र तव यशो राशिः यः वर्तते स यशो राशिः एतावत् महान अस्ति यत् तत्र मातुं न शक्नोति, किंतु तत्र माति। यशो राशिः तव यान वर्तते यत् यशो राशेः प्रवेशः विशाले भुवनत्रितयोदरे भवितुं न शक्नोति, किंतु तथापि आश्चर्यस्य विषयः वर्तते यत् तव यशो राशिः तत्र माति प्रवेशं लभते भुवनत्रितयोदरे प्रविशति। यद्यपि तव यशो राशिः कीर्ति राशिः मातुं भुवनत्रितयोदरे प्रवेष्टुम् अशक्यः अस्ति। तर्हि कविना उच्यते हे भूपाल,
भुवनत्रितयो विशालं भुवनत्रितयोदरम् आश्चर्यस्य विषयः वर्तते यत् यस्मात् कारणात् अत्र भुवनत्रितयोदरे तव मातुम् अशक्यः अपि प्रवेष्टुम् अशक्यः अयोग्यः अपि यशो राशिः माति। अत्र यशो राशिः आधेयः अस्ति। आधारः वर्तते भुवनत्रितयोदरम्। भुवनत्रितयोदरम् भुवनत्रितय मध्यम भुवनत्रितयाभ्यन्तरम् आधारः वर्तते यत्र वर्णनीयस्य राज्ञः यशो राशिः माति। अत्र कविना वर्णनीयस्य राज्ञः यशो राशेः महत्त्वं प्रतिपादयितुम् इष्टं वर्तते। अत्र मातुम् अशक्यतया महत्त्वेन विवक्षितः वर्तते। यशो राशिः उक्तः स मातुम् अशक्यः अस्ति। एतत् कथनेन प्रतीयते यत् यशो राशिं महान्तं वक्तुम् इच्छति कविः। यशो राशेः महत्त्वं प्रतिपादयितुम् इच्छति। एष यशो राशिः अत्र आश्रितः वर्तते, आधेयः वर्तते। भुवनत्रितयम् आधारः अस्ति। किंतु महानपि यशो राशिः भुवनत्रितये प्रविशति। अतः मानकर्तृत्वेन प्रवेशकर्तृत्वेन अत्र यशो राशेः महत्त्वं प्रतिपादयितुम् इष्टं वर्तते। तो यशो राशेः अपेक्षया अत्र तनुः वर्तते स्वल्पत्वेन विवक्षितः वर्तते। भुवनत्रयस्य अभ्यन्तरभागः। तो यशो राशेः अपेक्षया यशो राशिः यह आधेयः वर्तते। यह महत्त्वेन विवक्षितः वर्तते यशो राशिः। तस्य अपेक्षया कविः वक्तुम् इच्छति यत् भुवनत्रितयम् आधारः स्वल्पं वर्तते। एवं स्वल्पस्यापि भुवनत्रितय रूपस्य आधारस्य अत्र आधिक्यं वर्णितं। यतोहि तत्र यशो राशिः प्रवेशं प्राप्नोति, प्रवेशं करोति।
एवं अत्र मातुम अशक्यत्वेन महत्वेन विवक्षितः यः यशो राशिः आधारः वर्तते तस्य मानकर्तृत्वेन ततः यशो राशेः अपेक्षया तनुः अपि स्वल्पः अपि यः भुवनत्रय रूपः आधारः वर्तते तस्य आधिक्यं यत्र कविना उक्तम् तो भुवनत्रितयस्य वर्ण्यमानम् आधिक्यम् अत्र वर्णनीयः यः यशो राशिः वर्तते तस्य यशो राशेः प्रकर्षे एव विश्राम्यति। अत्र आधेयस्य यशसः यद्यपि विपुलता वर्तते अतः तदपेक्षया तनुः वर्तते भुवनाभ्यन्तरभागः भुवनत्रितयाभ्यन्तरभागः स्वल्पः वर्तते एवं तस्य भुवनत्रितयस्य अभ्यन्तरभागस्य यशो राशेः आधेयस्य अपेक्षया वर्ण्यमानम् आधिक्यम् एव अत्र चारुता हेतुः अस्ति चमत्कार हेतुः वर्तते अतः अधिकालंकारः अत्र वर्तते। अत्र यशो राशि रूपा ध्येयापेक्षया भुवन तृतीयाभ्यंतर रूपस्य आधारस्य अधिकता वर्णिता। एवं अत्र समासेन वक्तुं शक्यते यत् अस्मिन् उदाहरणे वस्तुतः यदि वयं चिन्तयामः तर्हि भुवनत्रितयस्य अभ्यन्तरभागः वस्तुतस्तु विशालतमः अस्ति। तदपेक्षया यशो राशेस्तु न्यूनता एव वर्तते, अल्पता एव वर्तते। किंतु अत्र कवेः विवक्षा अस्ति यत् यशो राशिः भुवनत्रितय मध्यभागापेक्षयापि अधिकः अस्ति, महान् अस्ति, महत्तरः वर्तते यशो राशिः। तदपेक्षया भुवनत्रितयाभ्यन्तरं न्यूनम् अस्ति, स्वल्पम् अस्ति। एवं विवक्षावशात् आधेयस्य यशो राशेः अपेक्षया भुवनत्रितयोदरस्य स्वल्पत्वं वर्तते। एवं स्वल्पत्वे सत्यपि आधारस्य भुवनत्रितयस्य महत्त्वम् एव अत्र वर्णितं, यतो हि तत्र यशो राशेः प्रवेशः अत्र प्रतिपादितः।
एवं स्वतः सिद्धस्य भुवनत्रितयोदरस्य महत्वस्य पुनः प्रतिपादनं यदत्र वर्तते शब्देन तेन यशो राशेः आधिक्यं प्रस्तुतः यः वर्णनीयः राजा वर्तते तस्य राज्ञः प्रकर्षः अत्र बोधयितुं विवक्षितः भवति। एवं प्रस्तुतस्य वर्णनीयस्य राज्ञः प्रकर्षस्य विवक्षया अत्र यशो राशेः अपेक्षया उक्त दिशा स्वल्पस्यापि भुवनत्रितयोदरस्य अधिकतरतायाः वर्णनम् अधिकालंकारः अस्ति। एवं अत्र आधेय यशो राशेः अपेक्षया भुवनत्रितय रूपस्य आधारस्य आधिक्यं वर्णितम् येन प्रस्तुत वर्णनीय नृपस्य उत्कर्षः ज्ञायते। एवं आधारस्य यत्र आधेयापेक्षया आधिक्यं वर्ण्यते तस्य अधिकालंकारस्य उदाहरणम् अहो विशालं भूपाल भुवनत्रितयोदरं माति मातुमशक्योऽपि यशो राशिर्यदत्र ते इति भवति। अग्रे पुनः आधारापेक्षया आधेयस्यैव आधिक्यं वर्ण्यते। तत्र शिशुपालवधस्य इदं पद्यम् उदाह्रियते। युगान्तकाल प्रतिसंहृतात्मनः जगन्ति यस्यां सविकाशमासत तनौ ममुस्तत्र न कैटभद्विषः तपोधनाभ्यागम संभवा मुदा। अत्र वर्णितं वर्तते यत् यदा देवर्षिः नारदः भगवतः श्रीकृष्णस्य भवनं प्रविशति, द्वारकाम् आगच्छति, तदा देवर्षेः तपोधनस्य तपः एव धनं यस्य वर्तते तस्य तपोधनस्य तपस्विनः नारदस्य आगमनेन भगवती श्रीकृष्णे महान हर्षः जातः, हर्षाः जाताः, मुदः जाताः, आनन्दाः जाताः। ते आनन्दाः
तस्मिन् भगवती श्री कृष्णे मातुम न शक्तवन्तः तेषाम् आनन्दानां तासां मुदाम भगवती मानम न अभवत। अर्थात एतावान आनंदः जातः, यह आनंदः भगवतः शरीरे प्रवेष्टुम न अशक्नोत। यावान भगवतः शरीरः यावत् भगवतः शरीरम ततोपि अधिकाः आनंदाः जाताः। भगवतः शरीरम कियद् विशालं वर्तते तर्हि उच्यते यस्मिन् भगवत् शरीरे प्रलय काले सर्वं जड़ चेतनात्मकं जगत सविकाशम सावकाशम तिष्ठति। एतत् समग्रम जगत यस्मिन् भगवतः शरीरे सविकाशम तिष्ठति सावकाशम तिष्ठति तस्मिन्नेव शरीरे एतावन्तः आनन्दाः जाताः ये प्रवेशम न लब्धवन्तः अधिकाः आनन्दाः जाताः। यथा कस्मिंश्चित् पात्रे अधिकं जलं दीयते तर्हि जलं तस्मिन् पात्रे न माति ततः बहिः प्रवहति। पात्र परिमाणापेक्षया यदि जल परिमाणम् अधिकं भवति तर्हि जलं तस्मिन् पात्रे न माति। एतदेव अत्र वर्णनं कृतं वर्तते। युगांत काल प्रतिसंहृतात्मनः युगांत काले प्रलय काले प्रतिसंहृताः आत्मानः आत्मनि उपसंहृताः जीवाः अथवा प्रतिसंहृतः सोदरे प्रवेशितः आत्मभूतः प्रपंचः समग्रः जगत् प्रपंचः येन तस्य भगवतः युगांतकाल प्रतिसंहृतात्मनः भगवतः यस्यां तनौ यस्मिन् शरीरे जगन्ति सर्वाणि ब्रह्मांडानि सविकाशं विकासेन सह आसत अतिष्ठन् तत्र तनौ तस्मिन्नेव शरीरे तपोधनाभ्यागम संभवाः तपोधनस्य तपः एव धनम यस्य तस्य नारदस्य अभ्यागमेन आगमनेन संभवाः याः संभवन्ति ताः मुदः हर्षाः न मुमुः।
मानं न कृतवत्यः नारदागमनजन्याः प्रीतयः तत्र तस्मिन् शरीरे तस्यान्तनौ अवकाशं न प्रापुः न प्राप्तवत्यः। कस्य तनौ तो कैटभद्विषः, कैटभ नामकस्य दैत्यस्य यह द्विट वर्तते शत्रुः, तस्य भगवतः श्रीकृष्णस्य कीदृशस्य तो युगान्तकाल प्रतिसंहृतात्मनः, युगान्तकाल प्रतिसंहृतात्मनः कैटभद्विषः यस्यां तनौ जगन्ति सविकाशम् आसत तत्र तनौ तस्यामेव तनौ शरीरे तपोधनाभ्यागम संभवाः मुदः हर्षाः न ममुः। सावकाशं यथा स्यात् तथा प्रवेशं न प्रापुः। अत्र